ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं तावत् वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तद्धितेषु रक्ताद्यर्थकप्रकरणं पठन्तः स्मः। अस्मिन् प्रकरणे अस्माभिः सर्वादौ सूत्रं पठितं तेन रक्तं रागात् इति। तेन रक्तम् इत्यस्मिन् अर्थे तत्र येन वर्णेन रञ्ज्यते नाम येन वर्णेन रज्यते नाम रञ्जनवाचकं रञ्जनद्रव्यं यद् भवति तेन वर्णेन यः पदार्थः अथवा यद्वस्तु रज्यते तत्र तेन रक्तम् इत्यस्मिन् अर्थे प्रत्ययः भवति। तत्र काषायेण रक्तं काषायं, मञ्जिष्ठेन रक्तं माञ्जिष्ठम् अपि च एतादृशानि उदाहरणानि साधितानि। ततश्च तत्र अग्रिमं सूत्रम् अस्माभिः पठितं लाक्षारोचनाट्ठक् इति। नाम तत्र लाक्षा इति शब्दात् रोचना इति शब्दात् च ठक् इति प्रत्ययः भवति, सः अणपवादः भवति। तेन रक्तं रागात् इत्यनेन अणविहितः आसीत्, परन्तु अत्र विशेषपरिगणनात् अण् न भवति इति अस्माभिः तत्र पठितम्। अतः लाक्षिकः रौचनिकः इति तत्र इत्येवमेव रूपाणि भवन्ति इति दृष्टम्। ततः अग्रे सूत्रं पठितं वार्तिकं पठितं शकलकर्दमाभ्याम् उपसङ्ख्यानं। शकलशब्दादपि ठक् प्रत्ययः, कर्दमशब्दादपि ठक् प्रत्ययः भवति। तत्र काशिकाकारस्यापि मतं ज्ञातं यत् अत्र अण् अपि भवति। अतः शाकलिकः कार्दमिकः, शाकलः कार्दमः इति अत्र रूपाणि दृष्टानि अस्माभिः। ततः वार्तिकं पठितं नील्या अन्। नीलिशब्दात् तेन रक्तम् इत्यस्मिन् अर्थे अन् इति प्रत्ययः भवति। तत्र नीलम् इति रूपम् अस्माभिः साधितं। ततश्च तत्र पीतात् कन् इति वार्तिकम् अन्यत् पठितं। तस्मात् वार्तिकात् कन् इति प्रत्यये सति पीतम् इति रूपम् अस्माभिः साधितं। ततश्च हरिद्रामहारजनाभ्यामै इत्यपि वार्तिकं पठितं। तत्र तेन वार्तिकेन ऐ प्रत्ययः विहितः। हारिद्रं माहारजनम् इत्यादीनि रूपाणि साधितानि। ततः सूत्रम् आरब्धमासीत् नक्षत्रेण युक्तः कालः इति। तस्य सूत्रस्य पदविभागः, पदपरिचयः अपि च सूत्रार्थः अस्माभिः दृष्टः। तत्र नाम नक्षत्रवाचकात् शब्दात् प्राग्दीव्यतीयाः प्रत्ययाः यथा यथं स्युः। नक्षत्रेण युक्तः कालः तत्र गम्यमानः यदि स्यात्। नक्षत्रयुक्तः चन्द्रमा नक्षत्रशब्देन तत्र विवक्ष्यते इति व्याख्यात्रा उक्तम्। नक्षत्रेण युक्तश्चन्द्रमाः एव तत्र विवक्ष्यते इत्यत्र अस्माभिः ज्योतिषशास्त्रीयव्यवस्था अपि द्रष्टव्या भवति। चन्द्रमाः अपि अत्र विवक्षणीयः इति तत्र भाष्ये किं स्वारस्यम् एतदर्थं भाष्यमपि एकवारं द्रष्टव्यमिति मया उक्तमेव आसीत्।
सद्यः व्याख्यात्रा यदुच्यमानमस्ति वयं तदनुसारम् अग्रे गच्छामः। तत्त्वबोधिनीकारेणापि एतादृशी व्याख्या कृता अस्माभिः दृष्टा। तर्हि नक्षत्रयुक्तश्चन्द्रमाः नक्षत्रशब्देन प्रकृते विवक्ष्यते। यस्मिन् काले तत्तन्नक्षत्रयुक्तश्चन्द्रमाः भवति, तत्तन्नक्षत्रकालयुक्तश्चन्द्रमाः भवति, तत्कथनाय तत्र यथाविहितः प्रत्ययः भवति। नाम सामान्येन चेत् प्राग्दिव्यतोण् इति भविष्यति, विशेषेण चेत् तर्हि सः प्रत्ययः तत्र विधातव्यः भविष्यति इति एतावत्पर्यन्तम् अस्माभिः अस्य सूत्रस्य अर्थविवरणमात्रं दृष्टम्। उदाहरणानि तु इदानीं द्रष्टव्यानि वर्तन्ते। उदाहरणेषु तत्र एतावान् विषयः अस्माभिः रक्ताद्यर्थकप्रकरणस्य तत्र प्रथमे पाठे पठितः। अद्य तावत् द्वितीयः पाठः अस्य रक्ताद्यर्थकप्रकरणस्य भवत्यारब्धः। तत्र वयम् अस्मिन् पाठे आदौ नक्षत्रेण युक्तः कालः इत्यस्य सूत्रस्य उदाहरणानि प्रथमतया द्रक्ष्यामः। तत्र कथयति पौषम् अहः, मूले उक्तं पुष्येण युक्तं पौषम् अहः इति, एवं खलु। कथयति व्याख्याता पुष्यशब्दात् अणि, नाम तेन नक्षत्रेण युक्तः कालः इत्यस्मिन् अर्थे नक्षत्रवाचकः यः शब्दः वर्तते पुष्य इति शब्दः, तस्मात् अणप्रत्ययः केन नक्षत्रेण युक्तः कालः इत्यनेन उच्यते अणि। नाम पुष्य अण इत्यवस्थायां तत्रैकं वार्तिकम् अस्ति, तद्वार्तिकम् अग्रे पठिष्यते। तिष्य पुष्ययोर्नक्षत्राणि यलोपः इति यलोपः, नाम एतेन वार्तिकेन केन तिष्यपुष्ययोर्नक्षत्राणि यलोपः इत्यनेन वार्तिकेन यलोपः अत्र भवति। नाम पुष्य इति शब्दे यः इय इति अस्ति तस्य यलोपः भवति, एवं खलु। तर्हि तत्र वस्तुतः प्रक्रियाक्रमे पुष्य नाम अण आसीत् खलु, पुष्य अण णित्वात् आदिवृद्धिः, पौष्य भत्वात् यकारोत्तरवर्तिनः अकारस्य लोपः, पौष्य इत्यवस्थायाम् अन्त्यः यः यकारः तस्य एतेन वार्तिकेन लोपः वक्तव्यः। तिष्य पुष्ययोर्नक्षत्राणि यलोप इति वाच्यम् इत्यनेन। अतः पौष सुप्रत्ययः तस्य स्थाने पूर्वरूपं पौषम् इति रूपं तत्र सिद्ध्यति, एवं खलु। तत्र अहः इति कालवाचकः तत्र शब्दः अहः गृहीतः, एवं खलु। अहः भवति दिनं, नाम तादृशं दिनं यस्मिन् दिवसे यः कालः अस्ति सः पुष्यनक्षत्रयुक्तः कालः वर्तते, तद्दिनं तत् अहः पौषम् अहः इत्युच्यते। अग्रे उच्यते पौषी रात्रिः, स्त्रियामपि उदाहरति। पौषी रात्रिः कथयति पुष्ययुक्तचन्द्रमसा युक्ता इत्यर्थः। अथवा तादृशी रात्रिः यस्यां रात्रौ यः कालः वर्तते सः कालः पुष्यनक्षत्रयुक्तः वर्तते इत्यर्थः। सम्यक्। तर्हि तत्र नक्षत्रेण युक्तः कालः इत्यनेन अण् पूर्ववत् पौष इति शब्दः साधनीयः, यलोपः वार्तिकेन कर्तव्यः। तदनन्तरं टिड्ढाणै द्वयसजघ्नैमात्र च तय ठक्ठैङ्कैङ्कुरपः इत्यनेन सूत्रेण स्त्रियां ङीप्
पौष इ, पौष इ, ततः पौषी, सुप्रत्ययः हल्ङ्यादिना तस्य लोपः, पौषी इति रूपं सिद्धं भवति। सम्यक् इति उदाहरणद्वयम् अत्र प्रदत्तम्। तत्र वृत्तिकारेण तावत् माघीरात्रिः, माघम् अहः एवं रीत्यापि उदाहृतं वर्तते। समीचीनम् इति प्रकृते अत्र उदाहरणम् अस्माभिः दृष्टं मूले। इदानीम् अग्रे किमुच्यते तद् द्रष्टव्यम्। व्याख्याता किं कथयन्नस्ति, नक्षत्रेणेति किम्, प्रत्युदाहरणानि यच्छन्नस्ति। नक्षत्रेण इति कुतः उक्तम्, कथयति चन्द्रेण युक्ता रात्रिः। केवलेन चन्द्रेण युक्ता रात्रिः अस्ति चेत् सा रात्रिः चान्द्री इत्यादिकं वक्तुं न शक्नुमः। कुतः, यतः तत्र नक्षत्रेण युक्ता रात्रिः इति अर्थः न विवक्षितः इति कृत्वा, यदि इति कृत्वा एव तत्र नक्षत्रेण इत्यस्य पदस्य ग्रहणं कृतं। यदि युक्तः कालः इत्येव करोति स्म तर्हि तेन रक्तं रागात् इत्यस्मात् तेन इति लभ्यते स्म एव, तेन युक्तः कालः इति अर्थः आयाति स्म सूत्रस्य। तर्हि चन्द्रेण युक्ता रात्रिः इत्यत्रापि तेन युक्तः कालः इत्यस्मिन् अर्थे तत्र चान्द्री रात्रिः इति अनिष्टः प्रयोगः, अनपेक्षितः प्रयोगः लभ्यते स्म। यद्यपि कदाचित् प्रकारान्तरेण चान्द्री रात्रिः इत्यपि सिद्ध्येत्, परन्तु प्रकृते तेन युक्तः कालः इत्यस्मिन् अर्थे तु चान्द्री रात्रिः, नाम अत्र अणं भवतु, एतदर्थं नक्षत्रेण युक्तः कालः इत्युक्तम्। समीचीनम् इति नक्षत्रेण इत्यस्य प्रयोजनं सूत्रे वर्तते। इदानीं पृच्छति कालः किम्, नाम कालः इत्यस्य पदस्य किं प्रयोजनं। तत्र कथयति पुष्येण युक्तश्चन्द्रमाः, नाम पुष्यनक्षत्रेण युक्तः एषः चन्द्रमाः इत्येव उच्यते। यदि कालः पुष्य तत्र कालविवक्षा यदि नास्ति तर्हि अपि अणप्रत्ययो न भवति। तत्र पुष्यनक्षत्रस्य यावान् कालः, नाम यावत् कालं यावत् तन्नक्षत्रं तिष्ठति तत्र कालविवक्षा अपि स्यात्। कालविवक्षा यदि नास्ति तर्हि अपि नक्षत्रवाचकात् शब्दात् अणप्रत्ययः भवितुं नार्हति। अन्यथा कालविवक्षाभावे पौषः चन्द्रमाः इति अनिष्टः प्रयोगः अत्र भवति स्म। तन्माभूत् एतदर्थं कालग्रहणं सूत्रे कृतम् इत्यर्थः। समीचीनम् इति इमानि उदाहरणानि सन्ति। अधुना अग्रे नाम अग्रिमं सूत्रं पठ्यते अस्माभिः। एतत् सम्बद्धमेव, परन्तु कश्चन तत्र इतोपि सिद्धान्तपक्षः अस्माभिः श्रोष्यते अथवा विशिष्टा व्यवस्था ज्ञास्यते उत्तरोत्तरम्। तत्र कथयति, सूत्रम् अस्ति लुबाविशेषे इति। लुप् इति प्रथमाविभक्तेः एकवचनं भवति, अविशेषे इत्यत्र सप्तमी विभक्तिः एकवचनं भवति। न विशेषः अविशेषः तस्मिन् अविशेषे नञ् तत्पुरुषसमासो भवति। तेन रक्तं रागात् इत्यस्मात् तेन इति नक्षत्रेण युक्तः कालः इति समग्रमपि सूत्रम् अनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एतत् सर्वमपि लभ्यते। सम्यक्
इदानीं सूत्रार्थः द्रष्टव्यः। कथयति तत्र व्याख्यात्रा तु आम् तत्र सूत्रार्थकथनविषये व्याख्यात्रापि उच्यमानं वर्तते, परन्तु आरम्भात् मूले पश्यामः सूत्रार्थः कथमुक्तः। नाम सूत्रार्थस्य आरम्भात् पश्यामः। कथयति पूर्वेण विहितस्य लुप् स्यात् इति। पूर्वेण केन? नाम अस्मात् सूत्रात् प्राक्तनं सूत्रं, पूर्वं सूत्रं यद् वर्तते तत् किं? नक्षत्रेण युक्तः कालः इति तत्। तर्हि तेन युक्तः कालः इत्यस्मिन् अर्थे न इत्यनेन सूत्रेण यदुक्तं नाम तेन प्रत्ययविधानं खलु कृतं, तस्य लुप् स्यात्। लुप् च एकप्रकारकः लोपः एव इति प्रत्ययस्य लुक्ष्लुलुपः इति सूत्रपठनेन अस्माभिः पूर्वं ज्ञातमेव अस्ति। सम्यक्। एवं तर्हि तत्र नाम अस्माभिः इत्थं प्रकारेण नाम पूर्वेण यदुक्तं तस्य लुप् एतेन विधास्यते, परन्तु कदा इति खलु प्रश्नः जायते। तत् कथयति षष्टिदण्डात्मककालस्य अवान्तरविशेषश्चेन्न गम्यते इत्युच्यते। तत्र व्याख्याता कथयति षष्टिघटिकापरिच्छिन्ने काले एकैकस्मिन् एकैकेन नक्षत्रेण चन्द्रमा युज्यते इति स्थितिः। एवं खलु यथा अस्माभिः पूर्वमुक्तं पौषमाहः, पौषीरात्रिः, तत्र कालविशेषः यः वर्तते नाम परिगणितः कालः तत्र अस्ति। नाम अस्मिन् काले एव तत्र पुष्यनक्षत्रं भवति, तद् अस्माभिः अत्र विवक्षितं वर्तते। नाम तत्र एकस्मिन् अहोरात्रकाले षष्टिदण्डात्मकः कालः भवति। षष्टिदण्डात्मकः कालः नाम षष्टिघटिकायुक्तः कालः भवति। एकस्मिन् घण्टात्मके काले एका घण्टा इति यद् उच्यते, या व्यवह्रियते अस्माभिः अद्यतनसमये अस्मिन् काले, तत्र सार्धद्विघटयः भवन्ति अथवा घटिकाः भवन्ति। एकस्मिन् अहोरात्रकाले षष्टिः घटिकाः भवन्ति। तर्हि तत्र नाम किम् उक्तं पश्यन्तु, षष्टिदण्डात्मककालस्य अवान्तरविशेषश्चेन्न गम्यते। नाम सामान्येन यदा कथयामः अद्य पुष्यः नाम अद्य इदं नक्षत्रं, परन्तु अद्य शब्देन सामान्येन 24 यः कालः भवति सः अस्माभिः गृह्यते। नाम तत्र दिवाकालाय अपि अद्य इति व्यवहारं कुर्मः, रात्रिकालाय अपि अद्य इति व्यवहारं वयं कुर्मः। नाम सामान्येन कथनवेलायां नाम अद्य इदं नक्षत्रम् अस्ति, परन्तु कदा अस्ति इति तस्य साक्षात् अवान्तरभेदः यदा विवक्षितः न भवति, नाम अस्मात् समयादारभ्य एतत् समयं यावत् अस्य नक्षत्रस्य कालः वर्तते इति यदा न विवक्षितं भवति। आम्, अद्य तन्नक्षत्रं वर्तते, तन्नक्षत्रयुक्तः कालः अद्य वर्तते, रात्रौ वा दिवसे वा मध्याह्ने वा अपराह्णे वा पूर्वाह्णे वा कदा वा इति यदा विशेषेण न उक्तं भवति, अविशेषेण यदा कथयामः अर्थात् सामान्यतया यदा कथयामः तदा पूर्वसूत्रेण यदुक्तं तेन
तस्य लुप् भवति अर्थात् लोपः भवति। सम्यक्। पूर्वसूत्रेण तु यदुच्यते तत्र अवान्तरभेदः अस्माभिः निर्णीय उच्यते। यथा उदाहरणानि एव पश्यन्तु। पौषम् अहः नाम अद्यतनं यद्दिनं वर्तते तस्मिन् दिवसे अस्माकं दिनस्य अपि परिगणना भवति। सूर्योदयादारभ्य सूर्यास्तं यावत् वयं दिनस्य परिगणनां कुर्मः। ततः पौषी रात्रिः, रात्रेः अपि परिगणना वर्तते ज्योतिषशास्त्रानुसारेण। अतः तत्र नाम पौष इति यः शब्दः वर्तते, नाम तत्र यः नक्षत्रयुक्तः कालः अस्माभिः विवक्षितः वर्तते, सः कालः निश्चितः वर्तते। तत्र विशेषेण उच्यमानं वर्तते दिवसे, नाम अहनि इदं नक्षत्रं वर्तते, अतः एषः कालः पौष इदम् अहः पौषः वर्तते। पौषी रात्रिः, रात्रिः या वर्तते तत्र रात्र्याख्यः यः कालः वर्तते सः पुष्यनक्षत्रेण युक्तः वर्तते, अतः एषा रात्रिः पौषी इति कथयामः। नाम तत्र तत्तन्नक्षत्रस्य कालः विशेषतया उच्यते। यत्र तु तत्तन्नक्षत्रस्य कालः तत्तद्दिने विशेषेण न उच्यते, सामान्येन उच्यते। अद्य इदं नक्षत्रम्, अद्य नाम कदा, प्रातः रात्रौ वा अथवा कदापि तद्भवितुम् अर्हति। नाम अविशेषः यदा विवक्षितः भवति तदा तत्र पूर्वसूत्रेण यदुच्यते तस्य लोपः भवति इति सूत्रस्य अर्थः। तदेव षष्टिदण्डात्मककालस्य अवान्तरविशेषश्चेन्न गम्यते। गतसूत्रे तु षष्टिदण्डात्मके काले अर्थात् षष्टिघटिकायुक्ते काले, एवं खलु। तत्र एकस्मिन् अहोरात्रे तद् उक्तमेव, षष्टिः घटिकाः भवन्ति। तत्र यदा वयं विभज्य कथयामः, नैव अहनि एव तत्र पुष्यनक्षत्रम् अस्ति अथवा पुष्यनक्षत्रयुक्तः कालः वर्तते, अथवा रात्रौ एव एतावतीषु घटिकासु एव पुष्यनक्षत्रयुक्तः कालः वर्तते इति यदा वयं विशेषेण अर्थात् निश्चित्य कथयामः अथवा कालविशेषं निश्चित्य कथयामः, तत्रैव तेन नक्षत्रेण युक्तः कालः इति इत्यनेन उक्तः प्रत्ययः तिष्ठति। यदा तु अवान्तरभेदविशेषः न विवक्षितः भवति, नाम दिनात्मकः कालः, 24 होरात्मकः कालः, अत्र पुष्यनक्षत्रम् अस्ति, कदा अस्ति इति यदा विशेषेण न कथयामः अथवा विशेषेण न विवक्षामः तदा लुप् भवति इति सूत्रस्य अर्थः। अयञ्च विषयः अत्रैव दृढः कर्तव्यः, सूत्रार्थः अत्रैव दृढः कर्तव्यः। यदि सूत्रार्थस्य प्रकृते स्पष्टता नास्ति तर्हि अग्रे यः सिद्धान्तः अस्माभिः अस्मिन् सूत्रे चर्चयिष्यते तत्र कदाचित् पूर्णतया स्पष्टता नैव स्यात्। सम्यक्। तत्र व्याख्यातारं पुनः पश्यन्तु। षष्टिघटिका परिच्छिन्ने काले एकैकेन नक्षत्रेण चन्द्रमा युज्यते इति स्थितिः। नाम एकैकस्मिन् घटिका परिच्छिन्ने काले इत्यर्थः। यतः षष्टिघटिकाः भवन्ति तर्हि एकैकस्यां घटिकायां नक्षत्रेण, नाम एकैकेन नक्षत्रेण, नाम भिन्नभिन्ननक्षत्रेण चन्द्रमा तत्र युक्तः भवति इति। अधिकं तु ज्योतिषशास्त्रे द्रष्टव्यं। कथयति तस्य षष्टिदण्डस्य कालस्य अथवा घटिकात्मकस्य कालस्य अवान्तरविशेषः, अवान्तरविशेषः इत्यस्य अर्थं कथयति।
अहर्वा रात्रिर्वा न गम्यते चेत् इत्यर्थः। नाम अहः अमुकनक्षत्रकालेन युक्तः वर्तते अथवा रात्रिः अमुकनक्षत्रयुक्तेन कालेन युक्ता वर्तते वा इति एतादृशः तस्य षष्टिदण्डात्मकस्य कालस्य अवान्तरभेदः यदि न गम्यते तर्हि एव सम्यक् इति तु सूत्रार्थः। अधुना अत्र उदाहरणानि द्रष्टव्यानि। तत्र कथयति अद्य पुष्यः इति उदाहरणं दत्तवान्। कथयति अग्रे अद्य इति अव्ययम् अहोरात्रवाची अधिकरणशक्तिप्रधानम्। नाम अद्य इत्यनेन दिवाकालः एव गृह्यते इति नास्ति, रात्रिकालोऽपि गृह्यते, तादृशम् इदम् अव्ययं वर्तते इत्यर्थः। सम्यक्। अपि च अधिकरणशक्तिप्रधानं नाम अस्य अधिकरणत्वं भवति इति। अधिकरणं च किं तद्वयं जानीमः। अधिकरणार्थस्य शक्तिः अस्मिन् भवति, अस्मिन् अव्यये भवति। नाम शक्तिः नाम तादृशम् अर्थम् अधिकरणार्थम् एषः स्फोरयति। अद्य नाम अस्मिन् दिवसे इत्यर्थः। अग्रे कथयति इह तु अधिकरणशक्तिविनिर्मुक्तः, परन्तु अत्र उदाहरणे अधिकरणशक्तिप्रधानम् इदम् अव्ययं नास्ति। अधिकरणशक्तिः अस्मात् विनिर्मुक्ता वर्तते अथवा अधिकरणशक्त्या विनिर्मुक्तः एषः वर्तते। कथयति अधिकरणशक्तिविनिर्मुक्तः अहोरात्रकालः विवक्षितः अत्र नाम अत्र उदाहरणे। सम्यक्। तर्हि तत्र तत् किमर्थं तद् उदाहरणेन स्पष्टीभविष्यति। नाम अधिकरणशक्तिविनिर्मुक्तः अहोरात्रकालः एव कुतः अपेक्षितः, तद् उदाहरणं ज्ञात्वा अथवा सूत्रार्थे इतोपि चिन्तनं कृत्वा स्पष्टीभविष्यति, अग्रिमेण विवरणेन स्पष्टीभविष्यति। कथयति तथा च अयम् अहोरात्रः पुष्यचन्द्रमायुक्तः इत्यर्थः। नाम अहोरात्रः यः वर्तते सः पुष्यचन्द्रमायुक्तः वर्तते। अग्रे कथयति अहर्वा रात्रिर्वा इति विशेष अनवगमाद् अणो लुपु। नाम तत्र अस्मिन् अहोरात्रे काले, अहोरात्रात्मके काले दिनं दिवाकालः तत्र पुष्यनक्षत्रयुक्तः वर्तते वा अथवा रात्रिकालः पुष्यनक्षत्रयुक्तः वर्तते वा इति विशेषानवगमात्, नाम एतादृशस्य विशेषस्य अवगमः तत्र न भवति अथवा अवगमः तत्र न विवक्षितः भवति। अवगमः नाम अवगमनं, तत्र विवक्षितं न भवति इति कृत्वा अणः तत्र लुप् भवति, लोपः भवति इत्यर्थः। तदेव नाम पूर्वम् एतद् यद् उक्तवान् किं नाम अधिकरणशक्तिविनिर्मुक्तः अत्र अद्य शब्दः अद्य इति अव्ययं गृह्यते, अधिकरणशक्तिविनिर्मुक्तं गृह्यते। नाम तत्र अधिकरणत्वं तस्य दार्ढ्येन स्वीकृतं, तर्हि तु अद्य नाम रात्रौ अपि दिवा अपि उभयत्रापि पुष्यनक्षत्रमस्ति इति तत्र प्रतीतिः जायेत। अत एव तस्य अधिकरणशक्तिप्राधान्यम् अत्र न स्वीकृता। कुतः अविशेषः न स्वीकृतं, कुतः अविशेषः अत्र विवक्षितः वर्तते। नाम साक्षात् अधिकरणशक्तिप्राधान्यम् अत्र न स्वीकृतं, परन्तु तदेव यस्मिन् काले पुष्यनक्षत्रं वर्तते तत्र तु अधिकरणत्वम् अस्य स्वीकर्तव्यमेव तादृशस्य कालस्य, परन्तु तत्कालं वयं न जानीमः खलु, अथवा सः कालः अस्माभिः न विवक्षितः वर्तते, यत् कस्मिन् समये तत्र पुष्यनक्षत्रयुक्तः कालः वर्तते, दिवा वा रात्रौ वा अथवा किञ्चित् रात्रौ अपि किञ्चित् दिवा अपि वा। अतः वयं तत्र विशेषेण न कथयन्तः स्मः, वयं तत्र अविशेषेण कथयन्तः स्मः इति कृत्वा एव अत्र अविशेष्यविवक्षायां
गतसूत्रेण यदुच्यते तस्य लुप् भवति। कस्य किमुच्यते? अण् इत्युच्यते, तस्य अणः लुप् भवति इत्यर्थः। तर्हि तत्र उदाह्रियते अद्य पुष्यः इति। तर्हि तत्र विग्रहः कथं कर्तव्यः? पुष्येण युक्तः कालः अद्य इति वक्तव्यं। साक्षात् पुष्येण युक्तः कालः इति वक्तुं न शक्नुमः। पुष्येण युक्तः अहः अर्थात् दिनम्, अथवा पुष्येण युक्ता रात्रिः इति वा वयं वक्तुं नैव शक्नुमः। अस्माभिः तत्र पुष्येण युक्तः कालः अद्य इति वक्तव्यम्। अद्य कदा, स एव विशेषः अस्माभिः अत्र नोच्यते। अथवा अद्य कदा इति विशेषः यदा गम्यमानः न भवति तदा तत्र नक्षत्रेण युक्तः कालः इत्यनेन विहितः यः अण्, अत्रापि अणः विधानमादौ कर्तव्यं, पश्चात् तस्य लुप् केन? अनेन सूत्रेण, लुबविशेषे इत्यनेन। अतः अद्य पुष्यः, तर्हि प्रयोगेणैव ज्ञातव्यं। यदि पौषम् अहः इति कथयति तर्हि तत्र तस्य नक्षत्रस्य कालस्य विशेषेण कथनं क्रियमाणम् अस्ति इत्यर्थः। नाम अद्यतनं तत् अद्यतनः यः दिवाकालः वर्तते तत्र यन्नक्षत्रं तद्युक्तः कालः एतावान्। यदि कथयामः अद्य पुष्यः इति तर्हि आम्, रात्रौ वा दिवा वा इति भेदः अत्र न गम्यमानः वर्तते। अतः सामान्येन इदम् उच्यते, विशेषेण इदं नोच्यते इति। यद्यपि गणनया ज्योतिर्विदः अथवा ज्यौतिषिकाः गणनया अद्य पुष्यः इत्युच्यते सति 24 तत्र षट्षष्टिका घटिकात्मके काले गणनया तत्र साक्षात् तावन्तं कालं निश्चित्य अस्माकं पुरतः दद्युः। भोः, इदं नक्षत्रं किञ्चित् अस्मिन् काले अस्ति, किञ्चित् अस्मिन् काले अस्ति, अतः एतावतः कालः, एतावान् कालः अत्र निश्चितः जातः। विशेषेण वक्तुं शक्नुमः अस्मिन् काले अस्य नक्षत्रस्य स्थितिः वर्तते, अथवा अयं कालः एतन्नक्षत्रयुक्तः वर्तते। परन्तु सत्यं तद् कर्तुं शक्येत, परन्तु सामान्यव्यवहारकाले यदा केनापि पृष्टम् अद्य किं नक्षत्रम् अथवा किं नक्षत्रयुक्तः कालः अद्य, तदा वयं कथयामः अद्य पुष्यः इति कथयामः। तर्हि तत्कथनसमये नाम यदा तत्कथनसमये अद्य रात्रौ वा दिवा वा कदा वा सन्धिवेलायां वा कदा वा पुष्यनक्षत्रेण युक्तः कालः भवति इति यदा तद्वचनेन गम्यमानं न भवति, अथवा निश्चितः विशेषः कालः यदा विवक्षितः न भवति, तदा तत्र पूर्वेण उक्तस्य प्रत्ययस्य लोपः भवति। द्वयोः सूत्रयोः अयमेव भेदः। पूर्वं विशेषेण निश्चितस्य कालस्य निर्देशः क्रियते, अस्मिन् काले एव इदं नक्षत्रं। प्रकृते तु तादृशस्य निश्चयस्य विशेषः न भवति, अविशेषः भवति। सामान्येन उच्यते अद्य पुष्यः, अद्य कदा इति विवक्षा न तत्र भवति इति भेदः बुद्धौ अत्र स्थापनीयः। द्वयोः सूत्रयोः कार्ये च अस्माभिः एतं भेदं पुरस्कृत्य तत्र दृष्टिः कर्तव्या। सम्यक्। एवञ्च इति अयं भवति कश्चन विशेषः अत्र। काशिकाकारेण अपि इदमुदाहरणमपि दत्तं यदस्माभिः कौमुद्यां पठितं। पुष्येण युक्तः कालः पुष्यः। अपरमपि दत्तम् अद्य कृतिका, अद्य पुष्यः इति तु दत्तमेव, अद्य कृत्तिका, अद्य रोहिणी इति। तत्र प्राक्तनसूत्रेण उक्तः प्रत्ययः भवति, परन्तु पश्चात् तस्य लुप् भवति इत्यर्थः।
समीचीनम्। इदानीम् अग्रे अत्र एतत् सूत्रसम्बद्धाः केचन विशिष्टाः विचाराः क्रियन्ते। तत्र कथयति कथं तर्हि इति। मूले पश्यन्तु। कथं तर्हि पुष्ययुक्ता पौर्णमासी पौषी इति प्रत्ययस्य लुप् खलु उच्यते। तर्हि पुष्ययुक्ता पौर्णमासी नाम पुष्यनक्षत्रेण युक्ता पौर्णमासी। पौर्णमासी इति कालवाचकः शब्दः अस्ति खलु। सा पौर्णमासी पौषी इति कथं नाम अयं प्रयोगः कुतः कुतः नाम अत्र का आपत्तिः प्रयोगाय पौषी इति प्रयोगाय तदुच्यते। पौर्णमास्याः षष्टिदण्डात्मिकायाः अवान्तरविशेष अनवगमात् इह लुप् स्यादित्याक्षेपः इत्युच्यते। पङ्क्तेः अर्थं अर्थं ज्ञातुं यत्नं कुर्वन्तु। व्याख्यातुः नाम पौर्णमासी या भवति तत्र पक्षस्य प्रतिपत्तिथेः आरभ्य चतुर्दशेः अनन्तरं या तिथिः आयाति तस्याः पञ्चदश्याः तिथेः नाम पौर्णमासी इति खलु भवति। सा षष्टिदण्डात्मिका इति उच्यते। तस्याः षष्टिदण्डात्मिकायाः अवान्तरविशेष अनवगमात् नाम तस्याः नाम पौर्णमास्यां यावान् कालः भवति सः कालः दण्डात्मिका युक्तः कालः। सम्यक्। तत्र अवान्तरविशेषस्य अनवगमात् नाम तस्मिन्नपि काले नाम तर्हि षष्टिदण्डात्मकः कालः यदि पौर्णमास्याः वर्तते तर्हि तत्र दिवाकालः अपि अस्ति रात्रिकालः अपि अस्ति। एवं खलु। तत्र वयं कथयामः अस्मिन् दिवाकाले नाम तत्र वयं यदा तु एवं कथयामः किं पौषम् अहः तर्हि तत्र विशेषेण वयं परिगणय्य कथयामः इदम् अहः पौषनक्षत्रयुक्तं वर्तते। तत्र तु तेन नक्षत्रेण युक्तः कालः इत्यनेन विहितः यः अणु सः युज्यते। सः तत्र तिष्ठत्यपि तस्य लोपः न भवति। कुतः यथा विशेषं पुरस्कृत्य वयं कथितवन्तः। एवमेव पौषी रात्रिः तत्रापि रात्र्यात्मकः कालः अस्माभिः विशेषेण तत्र उक्तः। परन्तु अविशेषेण यदा उक्तम् अद्य पुष्यः अद्य नाम षष्टिदण्डात्मकः कालः इत्युच्यते। परन्तु तस्मिन् इदानीं षष्टिदण्डात्मके काले समग्रेपि काले पुष्यनक्षत्रं भवति इति तु न भवति खलु। तावान् दीर्घः कालः एकस्य नक्षत्रस्य न भवति खलु। अतः रात्रौ वा दिवा वा इति एतादृशः विशेषः यदा न विवक्षितः भवति अद्य वर्तते पुष्यनक्षत्रं तदा तस्य लोपः भवति। एतद् यथा पूर्वम् अस्माभिः प्रतिपादितं तद्वत् पौर्णमास्याः विषये अपि अस्ति वा न वा। पौर्णमासी का भवति नाम षष्टिदण्डात्मकः षष्टिदण्डात्मककालावच्छिन्ना भवति नाम पौर्णमास्यामपि षष्टिदण्डात्मकः कालः भवति अथवा षष्टिघटिकात्मकः कालः तत्र भवति। नाम तत्र च षष्टिदण्डात्मके काले च एकं दिनं भवति एका च रात्रिः भवति वा न वा। तर्हि समग्रे अपि दण्डात्मके काले पुष्यनक्षत्रं स्यात् इति तु वक्तुं न शक्नुमः। नाम पौर्णमासी यस्मिन् काले वर्तते तत्र दिवाकाले वा रात्रिकाले वा क्वचित् वा पुष्यनक्षत्रम् अस्ति। समग्रा अपि पौर्णमासी अथवा पूर्णिमाकालः
समग्रोऽपि पूर्णिमाकालः पुष्यनक्षत्रेण युक्तः भवति इति भवेत् वा? न खलु? एवं वा न वा? भवति वा न वा इति इतोपि सूक्ष्मतया तत्र ज्योतिषिकाः एतं विषयम् अवगन्तुं शक्नुवन्ति। वयमपि अवगन्तुं शक्नुमः। यथा यथा पौर्वापर्यमत्र प्रसङ्गस्य वर्तते तदनुसारम् अत्र अस्माभिः चिन्तनं कर्तव्यम्। एवं खलु? तर्हि पौर्णमासी कालः पूर्णिमाकालः यः वर्तते सः कालः केवलः दिनात्मकः, नाम दिवाकालः एव नास्ति, न च सः रात्रिकालः एव वर्तते, सः षष्टिदण्डात्मकः कालः वर्तते। एकस्मिन् अहोरात्रे च षष्टिदण्डात्मकः कालः भवति इति उक्तमेव। सम्यक्। तर्हि पौर्णमास्याः षष्टिदण्डात्मिकायाः अवान्तरविशेषावगमनं भवति। एवं खलु? नाम कस्मिन् काले पौर्णमास्याम् इदं नक्षत्रं वर्तते। तर्हि पौर्णमास्यां चिन्तयन्तु पुष्यनक्षत्रं, पुष्यनक्षत्रयुक्तः कालः दिवा अस्ति अथवा रात्रौ अस्ति इति कथयामः वा न वा? तर्हि समग्रायां पौर्णमास्यां तु पुष्यनक्षत्रकालः न भवति। अतः तत्रापि षष्टिदण्डात्मककालस्य अवान्तरविशेषः यः अस्ति सः गम्यमानः न भवति यदा समग्रायाः पौर्णमास्याः परिगणनं कुर्मः। आं, पौर्णमास्यां पुष्यनक्षत्रयुक्तः कालः अस्ति। कदा अस्ति? रात्रौ अस्ति, दिवा अस्ति इति अवान्तरभेदः यदा अस्माभिः न गम्यमानः भवति तदा। आं, गणनया तु यदा वयं निश्चित्य कथयामः, आम् अस्मिन् काले अयं भेदः, अस्मिन् काले अस्य नक्षत्रस्य समयः वर्तते अथवा अयं कालः एतन्नक्षत्रयुक्तः वर्तते, तदा तु युज्यते। परन्तु पूर्णिमायां पुष्यनक्षत्रम् अस्ति इति यदा कथयामः तदा तस्य अवान्तरभेदः न गम्यते, दिवा वा रात्रौ वा इति अवान्तरभेदः, तादृशः भेदः न गम्यते। सामान्येन तत्र उच्यते, विशेषो न भवति। समीचीनं। तथा चेत् कथं पौषी पौर्णमासी इत्युच्यते? पौषी रात्रिः चेत् अङ्गीकुर्मः, समग्रायां रात्रौ अथवा तस्यां रात्रौ पुष्यनक्षत्रमस्ति। पौषम् अहः चेत् अङ्गीकुर्मः, अस्मिन् दिवसे पुष्यनक्षत्रमस्ति। परन्तु पूर्णिमा या वर्तते तत्र तु अवान्तरभेदः न गम्यते। यतः पूर्णिमा केवलायाः रात्रेः नाम न वर्तते, केवलस्य च दिनस्य नाम न वर्तते, तत्तु षष्टिदण्डात्मकस्य अहोरात्रस्य नाम वर्तते। तर्हि पुष्यशब्दात् नक्षत्रेण युक्तः कालः पौर्णमास्याम् इति विग्रहे कृते, तस्मात् यः अण उत्पद्यते तस्य लुप् खलु स्यात्। लुप् यदि स्यात् तर्हि तत्र पौषी इति रूपं न स्यात्, पुष्या इति रूपं स्यात्। यथा अद्य पुष्यः इत्युक्तं खलु, अथवा पौर्णमास्यां पुष्यः इति प्रयोगः कर्तव्यः स्यात्। पुष्या इत्यपि न, पौर्णमास्यां तत्र पुष्यनक्षत्रं वर्तते इति प्रयोगः कर्तव्यः स्यात्। अथवा पौर्णमासी पौषी इति तु उदाहरणं न स्यादेव। अथवा तत्र यः प्रत्ययः आगतः तस्य प्रत्ययस्य लुबविशेषे इत्यनेन लुप् स्यात् इत्यर्थः। पुष्या इति स्यात्, पौषी इति न स्यात्। वा न वा? तर्हि कथं, तदेव पृच्छ्यते, कथं तर्हि नाम अयं प्रयोगः कथं सम्भवति इत्युच्यते। प्रयोगः तु अस्ति, ज्योतिषशास्त्रे प्रसिद्धः प्रयोगः, लोके अपि व्यवह्रियते। आम्, एषा पौर्णमासी पौषी पौर्णमासी वर्तते इत्युच्यते। तर्हि अत्र
लुबविशेषे इत्यनेन सूत्रेण तत्र नक्षत्रेण युक्तः कालः इत्यनेन प्राप्यमाणस्य अणः लुप् प्राप्तः वर्तते, तथापि पौषी इति प्रयोगः साधनीयः वर्तते, सूत्रेण न सिद्ध्यति। सूत्रेण तु अत्र प्रत्ययस्य लोपः एव स्यात्। तदर्थं किं कर्तव्यं? तदर्थम् इदानीम् अत्र काचित् युक्तिः आश्रयणीया। सा युक्तिः अत्र आश्रीयते अग्रे ग्रन्थकारेण। कथयति तदेव व्याख्यात्रापि आक्षेपः तत्र यः उक्तः तं पुनः पठामः। कथयति कथं तर्हि इति पौर्णमास्याः षष्टिदण्डात्मिकायाः अवान्तरविशेष अनवगमात् लुप् स्यात् इत्याक्षेपः। तेन पौषी इति रूपं न स्यात्, अर्थात् पुष्या इति रूपं स्यादित्यर्थः। समाधत्ते नाम प्रयोगस्य समर्थनं कर्तुं समाधानं करोति। किं विभाषेति। मूले पश्यन्तु किमुक्तवान्। विभाषा फाल्गुनी श्रवणा कार्तिकी चैत्रीभ्यः इति सूत्रम् अग्रे पठिष्यते। एवं किल। इदं सूत्रं तत्र चतुर्थाध्यायस्य तृतीयपादस्य 23तमं सूत्रं भवति। अतः अग्रे आगमिष्यति एतत् सूत्रं, वयम् अग्रे पठिष्यामः। सम्यक्। किमर्थं तत् सूत्रमत्र दत्तम् इति चेत् कथयति। तन्मूले एव आदौ सर्वं पठित्वा गच्छामः। विभाषा फाल्गुनी श्रवणा कार्तिकी चैत्रीभ्यः इति निर्देशेन पौर्णमास्याम् अयं लुब् न इति ज्ञापितत्वात्। नाम पौर्णमास्याम् अयं लुप् न भवति इति एतेन अस्मिन् सूत्रे फाल्गुनी इति यः प्रयोगः कृतः, कार्तिकी चैत्री इति च यः प्रयोगः कृतः, तेन प्रयोगेण ज्ञापितं वर्तते। पश्यन्तु, एतानि सर्वाणि अपि नक्षत्रनामानि सन्ति। अश्विनी, भरणी, कृतिका, रोहिणी, फाल्गुनी। फाल्गुनी इत्यस्मात् फाल्गुनी इति सिद्ध्यति। कृत्तिका इत्यस्मात् कार्तिकी इति, चैत्र इत्यस्मात् चैत्री इति। सम्यक्। तत्र अस्य सूत्रस्य एकवारम् अर्थः अपि अस्माभिः द्रष्टव्यः। किं कथयति। फल्गुन्यादयः नाम फाल्गुनी शब्दः, श्रवणा शब्दः, कार्तिकी शब्दः, चैत्री शब्दः। फल्गुन्यादयः पौर्णमासी शब्दाः नाम कस्याश्चित् पौर्णमास्याः कथनाय एते शब्दाः प्रयुज्यन्ते। नाम एषा पौर्णमासी फाल्गुनी पौर्णमासी वर्तते, एषा पौर्णमासी श्रवणा पौर्णमासी वर्तते, अथवा एषा पौर्णमासी कार्तिकी पौर्णमासी वर्तते, एषा पौर्णमासी चैत्री पौर्णमासी वर्तते। अतः फल्गुन्यादयः शब्दाः अस्मिन् सूत्रे ये पठिताः वर्तन्ते ते पौर्णमासी शब्दाः वर्तन्ते। तेभ्यः विभाषा ठक् प्रत्ययः भवति। सास्मिन् पौर्णमासी इति संज्ञायाम् इत्यस्मिन् अर्थे। तच्च अस्माभिः विशेषेण अग्रे चतुर्थाध्यायस्य द्वितीयपादपठनवेलायां ज्ञास्यते। सम्यक्। प्रकृते तु तस्मात् सूत्रात् अस्माभिः ज्ञापकं स्वीक्रियमाणं वर्तते। किन्निमित्तं? पौषी पौर्णमासी अथवा पौर्णमासी पौषी इति प्रयोगसाधनाय इति। तज्ज्ञापकं कथं भवति इति ज्ञातव्यं वर्तते। तदर्थं पश्यन्तु व्याख्याता किं कथयति। नाम पौषी इत्यत्र अविशेषे सत्यपि अण न लुप्यते लुबविशेषेण। लुपः नाम
लुबविशेषे इत्यनेन सूत्रेण पौषि इत्यत्र अण् न लुप्यते, नाम पौर्णमास्याः विशेषणे सत्यपि अण् न लुप्यते। तत्र इदं यत् सूत्रं ज्ञापकम् अत्र दीयमानं वर्तते, विभाषा फाल्गुनी श्रवणा कार्तिकी चैत्रिभ्यः, तत् कथं ज्ञापकं भवति इति ज्ञातव्यं। कथयति, फाल्गुनी कार्तिकी चैत्री शब्दानां नक्षत्राणविशिष्टानां, ते नक्षत्रवाचकाः सन्तः पुनः अण् प्रत्ययसहिताः च वर्तन्ते। फाल्गुनी शब्दः, कार्तिकी शब्दः, चैत्री शब्दः। चैत्री शब्दः सत्यं, चित्रा इति नक्षत्रम् अस्ति खलु, चैत्र इति मासोऽपि अस्ति, अतः मासः न शङ्कनीयः अत्र। चित्रा इति नक्षत्रं शङ्कनीयं, नक्षत्रं चिन्तनीयम्। अतः सर्वेभ्यः नक्षत्रवाचकेभ्यः पश्यन्तु, अत्र अण् प्रत्ययः कृतः वर्तते। फाल्गुनी इत्यत्र वर्तते, कार्तिकी इत्यत्र वर्तते। फाल्गुनी शब्दात् फाल्गुनी, कृत्तिका शब्दात् कार्तिकी, चित्रा शब्दात् चैत्री इति, एवं खलु। अतः कथयति, चैत्री शब्द नाम एतेषां शब्दानां नक्षत्राणविशिष्टानां, नाम तेन नक्षत्रेण युक्तः कालः इत्यस्मिन् अर्थे अत्र अण् विहितः वर्तते। सम्यक्, फाल्गुनी कार्तिकी चैत्री इत्यादिषु कथयति, नक्षत्र अण् विशिष्टानां पौर्णमास्यां प्रयोगदर्शनेन, अपि च पौर्णमास्याः कृते एते शब्दाः प्रयुक्ताः वर्तन्ते। नाम फाल्गुनी इत्यस्य कः अर्थः, फाल्गुनी युक्ता पौर्णमासी, फाल्गुनी पौर्णमासी इत्यर्थः। कार्तिकी इत्यस्य कः अर्थः, कृत्तिका युक्ता अथवा कृत्तिका नक्षत्रयुक्ता पौर्णमासी, कार्तिकी पौर्णमासी। चैत्री इत्यस्य कः अर्थः, चित्रा नक्षत्रयुक्ता पौर्णमासी, चैत्री पौर्णमासी। स्वयं सूत्रकारेण तादृशाः प्रयोगाः कृताः वर्तन्ते खलु। यदि अपि च तत्रापि तादृशः एव अविशेषः अस्ति, यथा पौषी पौर्णमासी इत्यत्र अविशेषः अस्माभिः अधुनैव तत्र उपस्थापितः वा न वा, तत्रापि तादृशः एव अविशेषः अस्ति एव। तर्हि तत्रापि अविशेषः अस्ति यदि, तर्हि तत्रापि लुबविशेषे इत्यनेन सूत्रेण अणः लुप् कुतः न कृतः सूत्रकारेण वा न वा। अणिसत्येव तत्र अण्णन्तात् ङीप् तत्र लप्स्यते, अतः एव तत्र फाल्गुनी कार्तिकी चैत्री इत्यादीनि रूपाणि लप्स्यन्ते। अतः तत्र उच्यते नाम किं कथयति, पौर्णमास्यां प्रयोगदर्शनेन, नाम स्वयं सूत्रकारस्य तादृशाः प्रयोगाः दृश्यमानाः तत्र वर्तन्ते। कथयति, पौर्णमास्यां नक्षत्रयुक्तायां, नाम पुष्यनक्षत्रयुक्तायाम् इति अत्र चिन्तनीयं। पौर्णमास्यां पुष्यनक्षत्रयुक्तायाम् अथवा अन्यानि अपि नक्षत्राणि तत्र गृहीतुं शक्यन्ते, युक्तायां लुबविशेषे इत्ययं लुब्न इति ज्ञापितत्वात्, नाम तत्र सूत्रकारेण स्वयं ज्ञाप्यमानं वर्तते। नाम लुबविशेषे इत्यनेन लुप् न भवति इति ज्ञापितत्वात् पौषी पौर्णमासी इत्यत्र न लुबित्यर्थः। सम्यक्, सूत्रकारस्य निर्देशः तत्र प्रमाणं भवति। सूत्रकारस्य निर्देशः तत्र रूपं भवति। अतः वयं पौषी पौर्णमासी इति अविशेषे सत्यपि अणः लुपं न कुर्याम। तत्र सूत्रकारः तादृशव्यवहारे प्रमाणभूतः भवति। अन्यथा विभाषा फाल्गुनी श्रवणा कार्तिकी चैत्रिभ्यः इत्यस्मिन् सूत्रे सः फाल्गुनी कार्तिकी चैत्री इत्येतेषाम् अपि प्रयोगाणां, नाम एतेषां शब्दानामपि प्रयोगं न करोति स्म। तत्रापि सः लुबविशेषेण इत्यनेन लुपं कथयति स्म। तेन फाल्गुनी कृत्तिका
चित्राभ्यः इति किमपि सूत्रं रचयति स्म, परन्तु सः तथा सूत्रं न रचितवान्। सः तत्र अणसहितं नक्षत्रेण युक्तः कालः इत्यस्मिन् अर्थे अणसहितानि एव पदानि पठितवान्। तत्र पुष्येण नक्षत्रैः युक्ता पौर्णमासी इत्यस्मिन् अर्थे। पौर्णमासी च कश्चन कालवाचकः एव शब्दः। अतः तत्र सूत्रकारस्य इदं ज्ञापकम् एव तत्र प्रमाणं भवति यत् पुष्ययुक्ता पौर्णमासी पौषी इति भवितुम् अर्हति। तत्र लुबविशेषे इत्यस्मै यद्यपि यद्यदपेक्षितं तत् सर्वम् अस्ति, परन्तु सूत्रकारव्यवहारद्वारा अथवा सूत्रकारस्य ज्ञापनेन अत्र अविशेषे सत्यपि अणः लुप् न भवति, यः नक्षत्रेण युक्तः कालः इत्यनेन विहितः भवति इत्यर्थः। सम्यक् इति एवं युक्त्या एषः प्रयोगः अत्र साधितः। परन्तु अस्य प्रयोगस्य साधनाय तदेव सम्यक्तया नक्षत्रेण युक्तः कालः इत्यस्य अर्थः उदाहरणानां च स्पष्टता स्यात्, अर्थस्य उदाहरणानां च स्पष्टता स्यात्। ततः परं लुभविशेषे इति यत् नक्षत्रेण युक्तः कालः इति सूत्रेण सम्बद्धं सूत्रं वर्तते, यस्य अवगमनं नक्षत्रेण युक्तः कालः इत्यस्य अवगमनात् विना भवितुं नार्हति। लुभविशेषे इत्यस्य स्पष्टता यदि अस्ति तर्हि निश्चयेन अयं विचारः अत्र ज्ञापकविचारश्च स्पष्टतां याति। शोभनम्। अस्तु, तर्हि पौषी पौर्णमासी इति साधितं, परन्तु विचारः इतोपि न समाप्तः। विचारः अग्रे इतोपि वर्तते। तत्र पूर्वपक्षी इदानीं कथयति, आम् पौषी पौर्णमासी इति रूपं तु सिद्धं, परन्तु अन्यः अत्र कश्चन विचारः अस्ति। कथयति, ननु तर्हि श्रवणयुक्तपौर्णमास्यां, नाम श्रवणनक्षत्रयुक्तपौर्णमास्यां लुबभावात्, नाम कथञ्चित् लुब् न भवति अतः कृत्वा एव भवद्भिः पौषी इति रूपं साधितं खलु। तर्हि श्रवणयुक्ता या पौर्णमासी अस्ति सा यदि विवक्षिता भवति तत्रापि षष्टिदण्डात्मककालस्य अवान्तरविशेषस्य अनवगमात् यः लुबविशेषे इत्यनेन प्राप्तः भवति, यथा पौषी पौर्णमासी इत्यत्र प्राप्तः, तस्य ज्ञापकात् अथवा ज्ञापकबलात् अस्माभिः लुप् न भवति इति खलु उक्तं। तद्वत् तर्हि श्रवणयुक्तपौर्णमास्याः विषये अपि भवतु, तत्रापि लुप् न भवेत्। अतः तत्रापि यथा पौषी पौर्णमासी, फाल्गुनी पौर्णमासी, कार्तिकी पौर्णमासी, चैत्री पौर्णमासी इति यथा तत्र उक्तं, तद्वत् श्रावणी पौर्णमासी इति कथनीयम्। एवं खलु, श्रवणनक्षत्रयुक्ता पौर्णमासी श्रावणी पौर्णमासी इति कथनीयं सत्यं, परन्तु किमर्थं तर्हि तत्र सूत्रकारः सूत्रे, नाम यत् सूत्रम् अस्माभिः ज्ञापकार्थमत्र स्वीकृतं, किं विभाषा फाल्गुनी श्रवणात् कार्तिकी चैत्रीभ्यः, तस्मिन् सूत्रे किमर्थं श्रवणा इति पठति, तत्र किमर्थं सः अन्य पौर्णमासीवत्, यथा पौषी फाल्गुनी कार्तिकी चैत्री, तद्वत् तत्रापि श्रावणी इति किमर्थं पठति। तत्र लुभविशेषे इत्यनेन कुतः तस्य लुपं करोति एकस्य एव, तत्रापि श्रावणी इत्येव पठनीयम्। अतः सूत्रं विभाषा फाल्गुनी श्रावणी कार्तिकी चैत्रीभ्यः इत्येव सूत्रं पठनीयम् इति पूर्वपक्षिणा कश्चन पक्षः अत्र उपस्थापितः वर्तते। तत्र समाधानं तु
अस्माभिः अग्रिमे पाठे करिष्यते। अद्य तावत् एतावतः विषयान् श्रुत्वा बुद्धौ अवधारयन्तु। अग्रे अतीव रुचिकराः विचाराः अत्र वर्तन्ते, तान् विचारान् वयं ज्ञास्यामः। एतद्व्याजेन किञ्चिद्वा ज्योतिषशास्त्रस्यापि संस्कारः व्याकरणच्छात्राणामपि भविष्यति। अस्माकं तद् लाभाय एव वर्तते। तर्हि पश्यन्तु, एतेन इदमपि ज्ञायते अस्माकं पाणिनिः कथं सर्वशास्त्रपण्डितः आसीत्, वेदवेदाङ्गेषु सर्वत्र गतिमान् आसीत्। अतः एका अष्टाध्यायी यदि सम्यक् पठिता भवति तर्हि बहुषु शास्त्रेषु तत्र प्रवेशः भवितुम् अर्हति, तत्र नास्ति संशयः। भवतु मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते इत्येवं तत्र अस्य रक्ताद्यर्थकप्रकरणस्य द्वितीयः एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।